अस्य पशुभिः सह राष्ट्राण्यस्मा आधेहि यान्यासन् सवितुः सवे। विश्पत्नी सदने ऋतस्य अर्वाचीयेतम् धरुणे रगीणाम् अन्तर्वत्नी जन्यम् जातवेदसम् अद्धराणाम् जनयथः पुरोगाम् आरोहतम् दशतपुंशक्वरेर्मम ऋतेनाग्न आयुषा वर्चसा सह ज्योग्जीवन्त उत्तरामुत्तरागुम् समाम् दर्शमहम् पूर्णमासं यज्ञं यथा यजैः ऋत्वियपते स्थो अग्निरेतसौ गर्भम् दधाथाम् ते वामहम् ददे तत्सत्यम् यद्वीरम् बिभृथः वीरम् जनयिष्यथः ते मत्प्रातः प्रजनिष्येथे ते मा प्रजाते प्रजनयिष्यथः प्रजया पशुभिर्ब्रह्मवर्चसेन सुवर्गे लोके अनृतात् सत्यमुपैमि मानुषात् दैव्यमुपैमि दैवीम् वाचं यच्छामि शल्कैरग्निमिन्धानः उभौ लोकौ सनेमहम् उभयोर्वोभयोररुद्ध्वा अतिमृत्यन्तराम्यहम् जातवेदो भुवनस्य रेतः निरसिञ्च तमसो यज्जनिष्यते अग्निमश्वत्थ।